नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। सदाशिव समारंभां शंकराचार्य मध्यमाम् अस्मदाचार्य पर्यन्तं वन्दे गुरु परम्पराम्। परम सम्माननीयः व्यासश्री परिवारस्य महामान्याः सदस्याः गुरवः आचार्याः गवेषकाः मार्गदर्शकाः। अद्य भगवत्याः शारदाम्बिकायाः शुभाशिषा भगवद्विधानां विदुषां च प्रत्यक्ष आशीर्वादेन व्यासश्री परिवारस्य इयं ज्ञानगंगा यात्रा प्रचलिता अस्ति। अस्मिन् क्रमे अद्य वयम् अस्माकम् उत्कलीयः भारते विश्वे च लब्धप्रतिष्ठाः आचार्यः गोपबन्धु मिश्रवर्याः ये तु अमृतफलम् इत्यस्य कृते केन्द्र संस्कृत एकाडेमी पुरस्कारं प्राप्तवन्तः। बहुनां काव्यानां कर्तारः साहित्य व्याकरण दर्शनादि शास्त्रेषु अपि तलस्पर्शी विद्वांसः। बनारस हिंदू विश्वविद्यालयस्य संस्कृत विभागे आचार्यत्वेन कार्यम् इदानीं कुर्वन्ति। इतः पूर्वं सोमनाथ संस्कृत विश्वविद्यालये कुलपतयः आसन्। तेषां कृतिषु गवेषणाधारा अर्थात् अर्वाचीनानां विदुषां काव्यक्षेत्रे का दृष्टिः तां दृष्टिम् उदीकृत्य गवेषणाधारा कथं भविष्यति तस्मिन् विषये अद्य चर्चा भविष्यति। अस्माकं मित्रमणयः खड़गपुर विश्वविद्यालयस्य संस्कृत विभागाध्यक्षः डॉक्टर जगमोहन आचार्य महोदयः अद्य अस्माकम् आधारपुरुषाः भवन्ति। पूर्वस्मिन् काले यथा सर्वे विद्वांसः आसन् अर्थात् अस्माकं गुरवः आचार्य हरिकृष्ण सत्पथि महोदयः आध्यक्ष्यं वक्ष्यन्ति। शृङ्गेरीतः दुर्गासन रथ महोदयः एवं वैदिक मंगलवाक्यम् उपस्थापयिष्यन्ति। अस्माकं प्रिय गुरवः आचार्यः प्रमोद चंद्र मिश्र महोदयः स्वागत वाक्यं काव्यच्छलेन एव उपस्थापयिष्यन्ति। प्रशांत कुमार महला महोदयः एव कार्यक्रमं परिचालयिष्यन्ति। पश्यन्तु आदित्यवासरस्य चतुर्वादनं प्रायशः संस्कृत इतिहासस्य एकः महान् कालः भवेत्। यतोहि झटित्येव अस्माकं व्यासश्री परिवारस्य जनाः सम्पूर्णं भारतम् एकस्मिन् पटले एव दृश्यते। केरलतः नारायण महोदयः सन्ति, रतिकृष्ण महोदय झारखण्डतः सन्ति, दुर्गाशरण महोदय शृङ्गेरीतः सन्ति, सुनीलदेव महोदय जीएम कलेतः, सुशान्तराज महोदयः एव पुरीतः। अनेक प्रकारेण प्रायशः सर्वेषु राज्येषु जनाः विद्वांसः आगत्य अत्र अस्माभिः च संयुक्ताः सन्ति। इदानीम् अहम् अनुरुन्धे दुर्गासन रथ महोदयः एव वैदिक मंगलवाक्यम् उपस्थापयन्तु। तदनन्तरं प्रशांत महला महोदय कार्यक्रमम् अग्रे सारयिष्यन्ति। श्री गुरुभ्यो नमः। हरिः ओम्। विश्वानि देव सवितर्दुरितानि परासुव यद्भद्रं तन्न आसुव प्रणो यत्सत्वर्यमा प्रपूषा प्रसरस्वती प्रवाग्देवी ददातु नः अर्यमणं वरुणग्नो सोमामश्विना सरस्वती नः सुभगामयस्करत तन्नो वातो मयोः वातु भेषजं तन्माता पृथिवी तत्पिताद्यौः पुनस्तवादित्या रुद्रा वसवः समिन्धतां पुनर्ब्रह्माणो वसुनीथ यज्ञैः घृतेन त्वन्तन्वं वर्धयस्व सत्या सन्तु यजमानस्य कामा। हरिः ओम्। नीलाचल निवासाय नित्याय परमात्मने बलभद्र सुभद्राभ्यां जगन्नाथाय ते नमः। अभिमान्याः
महर्षि व्यासदेव राष्ट्रीय प्राच्य विद्या गवेषणा केंद्र पक्षतः समायोजितायाः शतकाव्य व्याख्यानमालायाः अंगभूतस्य अर्वाचीन काव्येषु गवेषणाधारा इति कार्यक्रमस्य सभापतयः बहूनां विश्वविद्यालयानां कुलपतिचराः प्रातस्मरणीयाः वाग्मिनः तलस्पर्शिणः विद्वांसः आचार्याः हरेकृष्ण सत्पथि महोदयाः येषाम् आशीर्वादेन येषाम् अनुकम्पया अयं कार्यक्रमः प्रचलति भवन्तः सर्वे जानन्ति ते कार्यक्रमस्य आदौ अस्माकं समेषां कृते आशीर्वचनं यच्छन्ति इति हेतोः तेषां गुरुचरणानां चरणकमलयोः आदौ अहं प्रणतिततिः विनिवेदयामि। पुनश्च अपरे ये भवन्ति अस्माकम् आचार्याः समेषां गुरवः श्री जगन्नाथ संस्कृत विश्वविद्यालयात् लब्धवसराः साहित्यशास्त्रेषु कृतभूरि परिश्रमाः न केवलं साहित्यशास्त्रे तत्र योगशास्त्रे अपि कृतभूरि परिश्रमाः तलस्पर्शिणः विद्वांसः आशु कवयः अस्माकम् आचार्याः प्रमोदचन्द्र मिश्र महोदयाः भवन्तः प्रतिरविवासरं शृण्वन्ति तेषां काचित् विशिष्टा शैली वर्तते। अस्माकम् आचार्य कविता व्याजेन अत्र उपस्थितेभ्यः सर्वेभ्यः स्वागतं कुर्वन्ति इति हेतोः तेभ्यः महोदयेभ्यः अपि व्यासश्री परिवार पक्षतः अहं साधुवादं कृतज्ञतां व्याहरामि अपि च तेषां चरणकमलयोः नतिततिः विनिवेदयामि। भवन्तः जानन्ति अस्य कार्यक्रमस्य ये भवन्ति समन्वयकाः ते भवन्ति छात्रवत्सलाः ते यत्र कुत्र निवसन्तु नाम यथा अस्माकं रविवासरस्य कार्यक्रमस्य कोऽपि बाधः न स्यात् इति हेतोः ते सदैव यतमानाः सन्ति। ते अपि आशु कवयः तलस्पर्शिणः विद्वांसः कृतभूरि परिश्रमः साहित्यशास्त्रेषु अस्माकम् आचार्याः बुद्धेश्वर षडङ्गी महोदयाः तेषामपि व्यासश्री परिवार पक्षतः अहं साधुवादं कृतज्ञतां विनिवेदयामि। अत्र भवन्तः श्रुतवन्तः कार्यक्रमस्य प्रारम्भे अस्माकं कार्यक्रमे यथा कोऽपि बाधो न स्यात् तदर्थं विघ्नोपशान्तये वैदिकमङ्गलाचरणं कृतवन्तः अस्माकं कनिष्ठ भ्रातृकल्पाः शृङ्गेरीतः दुर्गाशरणरथ महोदयाः तेषामपि अहं व्यासश्री परिवार पक्षतः साधुवादं कृतज्ञतां विनिवेदयामि। अद्य ये भवन्ति अस्माकं आधारपुरुषाः ते भवन्ति अस्माकं कनिष्ठ भ्रातृकल्पाः पश्चिमबंगे अवस्थितस्य खड़गपुर महाविद्यालयस्य संस्कृत विभागस्य विभागीय मुख्याः डॉक्टर जगमोहन आचार्य महोदयाः इमे अपि उत्कलीयाः सन्ति। अद्य तेषाम् आलोच्य विषयः वर्तते आचार्य गोपबन्धु मिश्र कृतिषु गवेषणाधारा। अस्माकम् आधारपुरुषाणां विषये अहं किञ्चित् इदानीं वक्तुम् इच्छामि। अस्माकम् आधारपुरुषाणाम् इदानीं यावत् 5 पुस्तकानि प्रकाशितानि सन्ति। तत्र मधुलता भवति एकं पुस्तकं यत्र संस्कृतकवितानां समाहारः वर्तते। पुनश्च रघुनाथायनं रघुनाथ पंडा महोदया भवन्ति तेषां गुरवः ममापि साक्षात् गुरवः भवन्ति। तेषां कृते अस्माकम् आधारपुरुषाः एकं पुस्तकम् उत्सर्गीकृतवन्तः रघुनाथायनम् इति नाम्ना। संस्कृत व्याकरण ओ गीता एकं पुस्तकं वर्तते तेषामपि। अपरन्तु शब्दप्रभा इति एकं रेफरेन्स् बुक् तेषामपि वर्तते। अनन्तरं पंचमं पुस्तकं भवति पथर ट्रांसलेशन फ्रॉम ओडिया टू बेंगली। एवं प्रकारेण तेषां 5 पुस्तकानि इदानीं यावत् प्रकाशितानि सन्ति। पुनश्च 35 अधिकानि पत्राणि शोधपत्राणि विभिन्नेषु पुस्तकेषु तत्र पत्रिकायां तेषां प्रकाशितानि सन्ति। अपि च ते भवन्ति बहूनां पुस्तकानां सम्पादकाः। सम्पादनं कार्यं ते सम्यक् कुर्वन्ति। रीतायनम् इति रेफर्ड रिसर्च जर्नल इन संस्कृत इत्यस्यापि ते सम्पादकाः भवन्ति। पुनश्च व्यासश्री अस्माकं या पत्रिका वर्तते तत्रापि ते एसोसिएट एडिटर रूपेण कार्यं कुर्वन्ति। पुनश्च ते बहुविधैः सम्मानैः सम्मानिताः सन्ति।
यथा व्यासश्री युव प्रतिभा सम्मानम, पुनश्च गुरुकुल प्रतिभा सम्मानम, नव मालती स्मृति सम्मानम, पंडित विनायक मिश्र स्मृति सम्मानम, स्नेह साहित्य श्रेष्ठ साहित्य सम्मानम, राष्ट्रीय शिक्षा रत्न अवार्ड 2020 महाराष्ट्रतः ते प्राप्तवन्तः। अपि च यंग टीचर ऑफ द ईयर 2020-21 खड़गपुर कॉलेज तः अपि ते प्राप्तवन्तः, अर्थात एभिः सम्मानैः ते सम्मानिताः सन्ति। इति हेतोः महत् सौभाग्यम् अस्माकं कनिष्ठ भ्रातरः डॉक्टर जगमोहन आचार्य महोदयाः अद्य अस्माभिः सह सन्नद्धाः सन्ति। अस्माकम् आमन्त्रणं स्वीकृत्य ते अत्र उपस्थिताः सन्ति। ते आलोचयिष्यन्ति आचार्य गोपबन्धु मिश्रकृतिषु गवेषणा धारा इति विषये। तर्हि आगच्छन्तु, वयं कार्यक्रमस्य प्रारम्भे भवन्तः जानन्ति अत्र उपस्थितेभ्यः सर्वेभ्यः आनुष्ठानिकरूपेण स्वागतं कुर्वन्ति अस्माकम् आचार्याः गुरवः प्रमोदचन्द्र मिश्र महोदयाः। इदानीम् आचार्याः अनुरुध्यन्ते, ते कृपया आनुष्ठानिकरूपेण स्वागतं कुर्वन्तु इति। आचार्यः। चतुर्मुखमुखं भोज वनहंस वधुर्मम, मानसे राजतां नित्यं सर्वशुक्ला सरस्वती। परम वन्दनीयाः अध्यक्षपादाः, उपस्थिताः समग्र देशस्य विद्वत्तल्लजाः, व्यासश्री परिवारस्य सर्वे सदस्याः, अस्माकं परमं सौभाग्यं व्यासश्री नामकम् अनुष्ठानमिदं प्रति रविवासरम् अपराह्ने 4 वादने अस्मान् आनन्दसागरे निमज्जयति। आनन्दसागर इति कथं न, एवं कदाचित् कदाचित् केचित् विवेचकाः समायान्ति ये अस्मान् परमानन्दसागरे निमज्जयन्ति। अत्र न सन्देहः, यतः इतः पूर्वं भवद्भिः श्रुतं स्यात् रेवाप्रसाद द्विवेदी महोदयानां सुपुत्राः यदा स्वकीयं व्याख्यानं प्रदत्तवन्तः, सर्वे विश्वविश्रुता विद्वांसः अपि एवं भूतं आनन्दं अनुभवन् यस्य तुलना नास्ति। एवं भूतं अपूर्वां आलोचनां विधातुं यदनुष्ठानं निरन्तरं यतते, साक्षात् 4 वादने प्रारम्भो भवति। तदनन्तरं विषयोपस्थापनादिकं सम्यक्तया प्रचलति। अनुष्ठानमिदं एवं कार्यं कुरुते यदर्थं सर्वे प्रतीक्षन्ते कदा तादृशी वेला आगमिष्यति। अद्य सम्प्रति तादृशी वेला समायाता। यद् भवति अर्वाचीन काव्य विमर्शस्य द्वितीय भागस्य 91तमं व्याख्यानम्। अस्मिन् व्याख्याने वयं श्रोष्यामः आचार्य गोपबन्धु मिश्र कृतिषु गवेषणाधारा। वस्तु नाम अस्माकम् अध्यक्षपादाः ये यथाकालं अस्मान् उद्बोधयिष्यन्ति, तेषां कण्ठतः यदा वयं किञ्चित् शृण्मः तदा तु आत्मविस्मृता भवामः। न केवलं एतत्, अपि तु समग्रस्य विश्वस्य महान् विश्वासः तेषाम् उपरि वर्तते। एते विद्वत्प्रवराः संस्कृतस्य मानं अवश्यं स्थापयिष्यन्ति। तदर्थम् अध्यक्षपादानां वयं स्वागतं कुर्मः। येषाम् उपरि विश्वासो विश्वस्य विदुषां सतां, सानन्दं स्वागतं तेषां श्रीहरे कृष्ण धीमताम्। विद्वद्वरेण्यानां कुलपति प्रवराणां आचार्य शेखराणां श्रीमतां हरे कृष्ण सतपथि महाभागानां स्वागतं सुस्वागतं विधाय वयं कार्यक्रमस्य प्रारम्भं कुर्मः।
अत्र आधारपुरुषत्वेन अद्य जगमोहन आचार्य महोदयाः सन्ति। तेषामपि वयं व्यासश्री ज्ञानमण्डपे स्वागतं कुर्मः। अयं तथ्यतः ज्ञानमण्डपः। सर्वेषां ज्ञानं वर्धते। प्रति रविवासरं नवीनानां आचार्याणां नवीनानां कृतीनां च विचारश्रवणात्। तदर्थम् आचार्याणां सुविदुषां जगमोहन धीमतां सादरं स्वागतं कुर्वे व्यासश्री ज्ञानमण्डपे। एवं भूतः जः अपूर्वः कार्यक्रमः निर्बाधं प्रचलति तत्र व्यासश्री परिवारस्य समन्वयकाः बुद्धेश्वर षडङ्गिनः एव अवश्यं वन्दनीयाः अभिनन्दनीयाः सन्ति। तेषामपि अस्मिन् समये वयं स्वागतं कुर्मः। व्यासश्रीर्विश्वविख्याता जेषामक्लान्तचेष्टया सस्नेहं स्वागतं तेषां बुद्धेश्वर षडङ्गिनां। व्यासश्री सम्प्रति न सीमिता अस्ति उत्कल राज्ये अथवा भारतदेशे, अपितु विश्वविश्रुता अस्ति। व्यासश्री विश्वविख्याता जेषां अक्लान्तचेष्टया, जेषां विद्वद्वरेण्यानां बुद्धेश्वर षडङ्गिनां अक्लान्तचेष्टया अविरतं स्वकीयं खाद्यपानादिकं विस्मृत्य जे अत्र संलग्नाः सन्ति तेषां वयं स्वागतं कुर्मः। व्यासश्रीर्विश्ववन्दिता अस्ति सम्प्रति। व्यासश्रीर्विश्वविख्याता जेषामक्लान्तचेष्टया सस्नेहं स्वागतं तेषां बुद्धेश्वर षडङ्गिनाम्। अत्र वयं पश्यामः जे संयोजकाः सन्ति प्रशांत कुमार महला महोदयाः। ते यथाकालं आगत्य संयोजना कार्यं चालयन्ति। सोत्साहं सानन्दं सहर्षं तेषां वयं स्वागतं कुर्मः। श्री प्रशांत कुमाराणां महलानां सुभद्रुषां सोल्लासं स्वागतं कुर्वे व्यासपीठे बुधान्विते। अत्र अनेके विद्वांसः समग्र देशस्य सस्नेहं सम्मिलिताः सन्ति। तेषामद्य मालिनी छन्दसा वयं स्वागतं कुर्मः। निरतिशय शुभेच्छा स्नेह सौहार्दपूर्णा मधुमय सुरभासा रक्षणोत्का बुधुखा इह सदसि सरागं संगता जे च तेषाम् अमित गुणयुतानां स्वागतं स्वागतं नः। अमित गुणयुतानां स्वागतं स्वागतं नः। निरतिशय शुभेच्छा संपन्नाः एते विद्वांसः अत्र संगताः सन्ति। केवलं संस्कृत भाषा रक्षणोत्काः। अतः तेषां वयं स्वागतं कुर्मः। निरतिशय शुभेच्छा स्नेह सौहार्दपूर्णा मधुमय सुरभाषा रक्षणोत्का बुधुघा इह सदसि सरागं संगता जे च तेषाम् अमित गुणयुतानां स्वागतं स्वागतं नः। जयतु भारतं जयतु संस्कृतम्। वयं कृतकृत्याः आचार्याः भवतां स्वागतवचनेन। इमे भवन्ति अस्माकम् आचार्याः गुरवः। भवन्तः श्रुतवन्तः कथम् अस्माकम् आचार्याः प्रत्येकस्य कृते भिन्न भिन्न छन्दसा ते स्वागतं वा कवितां विरचय्य ते स्वागतं कुर्वन्ति। इति हेतुः वयं धन्याः अस्माकम् आचार्याणां कृते। इति हेतुः व्यासश्री परिवार पक्षतः पुनः एकवारम् अस्माकम् आचार्याणां कृते साधुवादं कृतज्ञतां विनिवेदयामि। तेषां चरणकमलयोः प्रणतिततिः विनिवेदयामि। तर्हि मन्ये अद्य अस्माकम्
आचार्याः सभापतयः इदानीं यावत् अत्र उपस्थिताः न सन्ति, तर्हि अग्रे वयं गच्छामः। यदा अस्माकं सभापतयः आगमिष्यन्ति तदा ते आशीर्वचनं दास्यन्ति। तर्हि इदानीम् अहम् अनुरुन्धे अस्माकं ते आगमिष्यन्ति, किन्तु विलम्बः भविष्यति। इदानीं दिल्लीनगरे सन्ति कस्मिन् कार्यक्रमे। ते तु उक्तवन्तः यत् अहम् आगमिष्यामि, इदानीं कार्यम् अग्रे सारयन्तु। अस्तु, तर्हि इदानीम् अहम् अनुरुन्धे अस्माकम् आधारपुरुषान् डॉक्टर जगमोहन आचार्य महोदयान् ते कृपया तेषां विषयम् उपस्थापयन्तु इति। अद्य तेषां विषयः वर्तते आचार्य गोपबन्ध मिश्र कृतिषु गवेषणाधारा। जगमोहन मिश्र महोदय। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। वन्दनीयाः स्मरणीयाः व्यासश्री परिवारस्य आधारभूताः आचार्याः गुरुकल्पाः प्रोफेसर हरेकृष्ण सतपथी महोदयाः प्रणमामि। आचार्याः जस्य तत्त्वावधानेन अहं एकवर्षं यावत् कार्यं कृतवान्, संस्कृत मातुः सेवा कृतवान्। आचार्याः वन्दनीयाः प्रोफेसर प्रमोद चंद्र मिश्र वर्याः प्रणमामि तावत्। व्यासश्री परिवारस्य समन्वयकाः अग्रजाः मार्गदर्शकाः बुद्धेश्वर षडङ्गी महोदयाः संयोजकाः अग्रजः प्रशांत कुमार महाला महोदयाः जालपुटे उपस्थिताः समग्रे राज्ये जे जे विद्वांसः सन्ति तेषामपि अहम् अत्र प्रणमामि। आदौ तावत् अद्य विषयमस्ति गोपबन्धु मिश्र महोदयस्य कृतिषु गवेषणाधारा। व्यासश्री नूनमेव न केवल राष्ट्रे अपितु विश्वे सुपरिचिताः। कोरोना कालतः अद्यावधि वयं चलमानाः एव। तत्र अद्य अहं जस्य महोदयस्य विषये किञ्चित् वदामि। एते मान्याः अपि उत्कलीयाः सन्ति। मम विषयं भागत्रयेण अहं वदामि। आदौ तावत् तस्य वैयक्तिकपरिचयम्, अनन्तरं कृतिविषये कृतयः, अनन्तरं तत्र गवेषणाधारा किम् अस्ति। तत्र प्रथमं तावत् वैयक्तिकं परिचयं किम् अस्ति। उत्कलप्रदेशस्य नवदुर्ग नयागढ़ इति जनपदे एते मान्याः सन्ति। जनपदतः बिरुडा इति ग्राम अस्ति महोदयस्य ग्रामम्। पिता अपर्ति मिश्र महोदयाः, स्वर्गत माता स्वर्गत सुना देवी। महोदयस्य जन्म अक्टोबर मासस्य 13 तारिकायां 1959 अब्दे ग्रामे एव जातम्। अनन्तरं मध्यमा आदि परीक्षां समाप्य 1977 अब्दे श्री सदाशिव केंद्रीय संस्कृत विद्यापीठ सम्प्रति केंद्रीय संस्कृत विश्वविद्यालय यदस्ति ततः व्याकरण विषये प्रथम स्थानं नीत्वा उत्तीर्णः। अनन्तरमपि आचार्यं समाप्य अनन्तरं रवीन्द्रनाथस्य पीठभूमि शान्तिनिकेतनतः एमए अपि कृतवान्। तत्रापि प्रथम स्थानं अलङ्कृतवान्। तदनन्तरं एते मान्याः तत्र नव्य व्याकरणाचार्यः अपि केएसडी संस्कृत विश्वविद्यालय दरभंगातः पीएचडी अपि कृतवान्। पाटना विश्वविद्यालये परिभाषेन्दु शेखर ए क्रिटिकल स्टडी इति विषयं नीत्वा डिलीट अपि महोदयस्य अस्ति। तत्र डिलीट कृत पाणिनीय कृत प्रत्यय प्रयोग उपरि डिलीट एतद् तस्य शिक्षागत विषयम् अस्ति। अनन्तरं महोदयस्य अध्यापना विषयं किम् अस्ति। अध्यापक रूपेण आदौ तावत् 1980 वीर कुंवर सिंह विश्वविद्यालय आरा बिहारे कार्यं प्रारम्भं कृतवान्। ततः एव प्राध्यापक रूपेण ततः
अस्माकं BHU बनारस हिंदू विश्वविद्यालये प्राध्यापक रूपेण गतवान् ततः BHU मध्ये आचार्यः अपि मध्ये वयं जानीमः तत्र उक्तवान् किल श्री सोमनाथ संस्कृत विश्वविद्यालये गुजरात मध्ये कुलपति रूपेण अपि कार्यं कृतवान् अतः प्रशासनिक दक्षता शैक्षणिक दक्षता महोदयस्य बहु सम्यक् अस्ति। अस्मिन् मध्ये महोदयस्य अनन्तरं किम् अस्ति कर्मक्षेत्र मध्ये विदेश गमनमपि जातं बहुवारं बहुत्र विदेश गमनमपि जातं तत्र वयं सर्वे जानीमः ICCR मध्ये अस्माकम् आचार्याः विदेशे गमनं कुर्वन्ति तदनुरूपम् एते मान्याः ICCR सहयोगेन तत्र प्यारिस् मध्ये अतिथि अध्यापक रूपेण गतवान् 2010 तः तत्र प्यारिस् तः बहुत्र भ्रमणं कृतवान् तत्र किं किं कुत्र जर्मन मध्ये गतवान् बेल्जियम मध्ये गतवान् नेदरलैंड मध्ये गतवान् स्विट्जरलैंड अपि ऑस्ट्रिया इटली ग्रेट ब्रिटेन सर्वत्र गतवान् पुनः एते मान्याः सम्प्रति बहु कार्यनिपुणाः सन्ति संगठकः अपि सन्ति संगठकः प्रशासनिक दक्षता अपि अस्ति तत्र उत्तम आचार्यः अपि सन्ति तत्र सम्प्रति देशे विश्वे संस्कृत भारती इति संगठनं कार्यं कुर्वन्ति संस्कृत क्षेत्रे प्रचाराय प्रसाराय तत्र सम्प्रति एते मान्याः संस्कृत भारत्याः राष्ट्रीय अध्यक्षरूपेण कार्यं कुर्वन्ति संस्कृतस्य प्रचाराय संस्कृत सम्भाषण शिबिरस्य कार्यं सम्पादनार्थम् एते अपि विदेशे गतवान् तत् प्यारिस् तत्र संस्कृतस्य प्रचाराय प्रसाराय तत्र प्यारिस् मध्ये गतवान् जर्मन मध्ये अपि गतवान् संस्कृतस्य प्रचाराय अनन्तरं सम्मानिने अपि सम्मानिताः सन्ति विदेश अपि सम्मानितः एते मान्याः विदेश अपि सम्मानिताः प्यारिस् मध्ये हिरायामा इति सम्मानेन सम्मानिताः प्यारिस् इत्यत्र एकं संगठनम् अस्ति तत्र सम्मानिताः अनन्तरं 2015 मध्ये 2017 एते मान्याः आचार्य ब्रजवल्लभ द्विवेदी शैव भारती पुरस्कारेण पुरस्कृतः तत्र श्रीमद् जगद्गुरु विश्वाराध्य ज्ञान सिंहासन महापीठम वाराणसीतः सम्मानितः अनन्तरं 2018 मध्ये विशिष्ट पुरस्कारेण पुरस्कृतः उत्तर प्रदेश संस्कृत संस्थानतः लखनऊतः अस्माकं समन्वयकाः उक्तवन्तः किल 2023 मध्ये प्रतिवर्षं भवति साहित्य अकादेमी केन्द्र साहित्य अकादेमीतः पुरस्कारम् 2023 मध्ये 2022 निमित्तं केन्द्र साहित्य अकादेमी पक्षतः अनुवाद पुरस्कारेण पुरस्कृतः एतदपि सौभाग्यम् अस्ति उत्कल राजस्य विशिष्ट साहित्यिकः विश्व प्रसिद्ध साहित्यिकः मनोज दास तस्य मनोज दास महोदयस्य अमृतफल ओडिया भाषायाम् अमृतफल इति पुस्तकस्य अमृतफलम् इति नाम्ना अनुवादं कृत्वा साहित्य अकादेमी पुरस्कारेण पुरस्कृतः अनन्तरं तस्मिन्नेव अब्दे 2023 मध्ये महर्षि नारद पुरस्कारेण अपि पुरस्कृतः उत्तर प्रदेश संस्कृत संस्थान पक्षतः न केवलम् उपढौकनेन धनेन अपि पुरस्कृतः तत्र अस्ति अपि एते तर्हि इतः पश्यामः डॉक्टर गोपबन्धु मिश्र महोदयः अध्यापन क्षेत्रे प्रशासनिक क्षेत्रे सांगठनिक क्षेत्रे यथा साहित्य क्षेत्रे अपि इतोपि कृतभूरि परिश्रमाः सन्ति आधुनिक संस्कृत साहित्ये लब्ध कृति एव अस्ति एषः गद्य रचनायां यथा तथैव पद्य रचनायाम् अस्य प्रतिभा वर्तते सम्प्रति द्वितीय सोपाने वयं गच्छामः तत्र किम् अस्ति तत्र साहित्य रसिकः कथं साहित्य रसिकः कृतयः तेषां सामान्य परिचयः तत्र तेषु अपि भाग चतुष्टयं कृतं तत्र किम् अस्ति प्रथम आदौ तावत् यात्रा संस्मरणम् अनन्तरम् उपन्यासः अनन्तरं नाटक संग्रह अनन्तरम् अनुवाद तत्र प्यारिस् नगरे यथा आदौ तावत् तत्र कृतिषु प्रथमं किम् अस्ति इतोपि अस्ति तत्र महोदयस्य तत्त्वावधानेन 31 छात्राः PhD प्राप्तवन्तौ इतोपि सन्ति 6 छात्राः इतोपि महोदयस्य एकेडेमिक रिलेटेड पुस्तक मस्ट पुस्तकानि सन्ति इतोपि न केवलं वयं सर्वे जानीमः
आरण्यकम् एकं पत्रिका अस्ति 1994 तः चलति आरा बिहार तः आरण्यकमिति पत्रिकायाः सम्पादकद्वयेन कार्यं कुर्वन्ति ते मान्याः। पुनः प्यारिस् राष्ट्रीय ग्रन्थालये महाभाष्यादर्श इति पुस्तकस्य सम्पादनमपि महोदयः कृतवन्तौ। अनन्तरं किञ्चित् तस्य एकाडेमी तत् अभवत्, सम्प्रति तस्य मौलिककृति क्रिएटिविटी मध्ये किम् अस्ति। आदौ तावत् वयं पश्यामः तत् यात्रा संस्मरणं पुरस्तात् प्यारिस् प्रथममस्ति। पुरस्तात् प्यारिस् प्यारिस् नगरं गतवान् वयं जानीमः, अमुक्तवान् किल। प्यारिस् मध्ये यदा एषः महोदयः प्यारिस् गच्छति तत्र प्यारिस् तः बहु देशेषु अपि एकाडेमी कार्ये तस्य भ्रमणं भवति। तत्र फ्रांस देशस्य राजधानी प्यारिस् नगरी सुन्दरी अस्ति, आकर्षणीया अपि अस्ति। मिश्रवर्यः यदा गच्छति भारतीय सांस्कृतिक सम्बन्ध परिषदा नियुक्ता प्यारिस्, तत्र कुत्र गच्छति? सोवर्ण नोबेल विश्वविद्यालय, ततः अन्यत्र अपि भ्रमणं कुर्वन्ति। तस्मिन् समये प्यारिस् नगर्याः यथा स्वस्य सम्मुखे दृष्टवान्, अनन्तरं तस्य मनसि प्यारिस् नगर्याः चिन्तनम् आयाति। अनन्तरं एते विशेषतः प्यारिस् नगर्याः कला संस्कृति लोक व्यवहारादि यत् किमपि एतेन स्वस्य पुरस्तात् दृष्टः ज्ञातं विमृष्टं च तत् यात्रा संस्मरणं ग्रन्थरूपेण प्रकाशितं पुरस्तात् प्यारिस्। एतत् अनन्तरम् एतस्य विषयं इतोपि विषयस्य गुरुत्वं किम् अस्ति? हिंदी भाषायामपि अनुदितं पुरस्तात् प्यारिस् हिंदी भाषायामपि अनुदितम् अस्ति। पारावारे के पार नेशनल बुक ट्रस्ट ऑफ इंडिया एक प्रकाशन संस्था अस्ति, ततः प्रकाशितम् अस्ति पारावारे के पार। तो प्यारिस् नगर्याः सौन्दर्यं दृष्ट्वा एतत् प्रथममेव अस्ति महोदयस्य यात्रा संस्मरणं विषयम्। अनन्तरं द्वितीयम् औपन्यासिकः। तत्र उपन्यासत्रयं किञ्चित् मया पठितं, साक्षात् पुस्तकं नास्ति, किञ्चित् पुस्तकस्य मुखबन्धं पठित्वा यत् मम मनसि चिन्तनम् आयाति, सम्यक् उपन्यासम् अस्ति। और उपन्यासत्रयस्य विषयं भिन्नं भिन्नम् अस्ति, आशयमपि भिन्न भिन्नम् अस्ति, मार्गमपि भिन्न भिन्नम् अस्ति। तत्र उपन्यासत्रयं मुख्य उपन्यास अकथितं किञ्चित् मर्त्य प्रवासः विसङ्गतिः प्रथमम् उपन्यासम् अस्ति अकथितं किञ्चित्। उपन्यासस्य गुरुत्वम् अपि अस्ति। उपन्यासस्य नामकरणात् अनन्तरं लिखति पंचमाङ्कोत्तरम् अभिज्ञान शाकुन्तलम्। इतः गवेषणाधारा बहु सम्यक् भविष्यति। अनन्तरं यदि लेखितुम् इच्छन्ति मौलिकरचना, महोदयस्य उपन्यासं पठित्वा अपि मौलिकरचनाधारा अपि आगमिष्यति। शकुन्तलायाः विषयं तु भवति, कदा किं किं भवति वयं सर्वे जानीमः। पंचम अङ्कात् अनन्तरं शकुन्तलायाः विषयं परिवर्तनं भवति, अकथितं किञ्चित् किं किं वक्तुम् इच्छन्ति पुनः नेच्छन्ति, अस्ति नास्ति विषयं विचिन्त्य एतस्य महोदयस्य विषयं भवति अकथितं किञ्चित्। अहं चिन्तयामि मन्ये एतत् छाया अपि भविष्यति। हिंदी भाषायां छाया काव्यं भवति किल, छाया भाव अभिनव गीत गोविन्दं यथा तथापि एतदपि भवितुम् अर्हति। किन्तु नायक नायिका आधुनिकता कत्र प्रतिभाति। उपन्यास मध्ये विषयं तु अस्ति प्राचीनं, परन्तु विषयस्य मूलभूतं किमपि नास्ति। मूलभूत विषयम् अस्ति आधुनिकं। मम नायक नायिकायाः विषये किञ्चित् अग्रे वदामि। एते सर्वे बीटेक् एमटेक् कृत्वा एव नायक नायिका आधुनिक विषयमेव। तत्र प्राक्कथने लिखन्ति विश्वास महोदयः। वयं जानीमः विश्वास महोदयः श्रेष्ठ साहित्यिकः अस्ति संस्कृत भारत्याः। तदा जजातिरिव शर्मिष्ठा यथा अस्ति शकुन्तला भर्तृ बहुमता भव, तत्र जजाति तथैव विमृश्य अस्माकं मराठी भाषायाः सुप्रसिद्धः लेखकः तत्र जजाति इति काव्यं लिखति। तत् काव्यं पुनः ज्ञानपृष्ठ पुरस्कारेण पुरस्कृतः भवति। तथा एव तद् एकं वाक्यं नीत्वा काव्यं भविष्यति। तदेव मूलभूतं बीजम् एव अस्ति। तत्र आधुनिकतायाः
आधुनिक कथायाः प्राचीन कथायां च संगमनं सुचारुरूपेण कल्पितमस्ति अस्मिन् उपन्यासे। किम् अस्ति उपन्यासे कि विषय मध्ये किञ्चित् गच्छामः। तत्र किम् अस्ति गंगातटं, तत्र शकुन्तलायाः तु अस्ति कन्वाश्रमम्, अत्र गंगातटे आश्रमम् अस्ति। गंगातट आश्रमे तत्र हरिद्वारतः ऋषिकेशं यावत् मार्गस्य दक्षिणदिशि विद्यमान आश्रम। स्वामिनः के सन्ति? अभयानन्द इति स्वामी, गुरुपादाः सन्ति अभयानन्द। तत्र आश्रमे बहु जनाः आगच्छन्ति गच्छन्ति। तत्र महा तत्र एतस्य अस्माकम् उपन्यासस्य नायिका अस्ति जा, तस्य नाम प्रतीक्षा। एषा उज्जयिनी निवासिनी। प्रतीक्षा नाम्ना जे नायिका सा उज्जयिनी मध्ये निवसति। तत्र गंगायाः तटे किन्तु किमस्ति, नायिकायाः पितरौ अपि तत्र स्वामिनः अनुजायिनः सन्ति। अतः मध्ये मध्ये प्रतीक्षा अपि किं करोति, आश्रमे आगच्छति। तर मध्ये मध्ये यदा किमपि तस्य मनसि किमपि चिन्तनम् आयाति, तद् मनसः शान्तं करणार्थम् एषा आश्रमे आयाति। प्रत्येक किम् अस्ति, प्रतीक्षा बंगलूरु अनन्तरम् एषा यद्यपि सा किमस्ति अभियान्त्रिकी, बीटेक कृतवती, एमटेक अपि कृतवती संगणक विज्ञाने, अनन्तरम् उद्योगम् अपि करोति। एकं बेंगलुरु नगरे एकस्मिन् अन्ताराष्ट्रिय उद्योग संस्थायाः कार्यरता अस्ति एषा नायिका। तस्य नायकः कः अस्ति? नायकः अस्ति भोपाल वास्तव्यः नायकः। एषः अपि बेंगलुरुतः बीटेक एमबीए इति उपाधिं लब्ध्वा मुम्बै नगरे कार्यरता अस्ति। आधुनिकता कथं प्रतिभाति, पुनः शकुन्तला कथं मध्ये आगच्छति, तदेव किञ्चित् विचिन्तं मनसि बहु सुन्दरम् अस्ति। तर्हि वयं सर्वे जानीमः सम्प्रति किं भवति, फेसबुक फ्रेंड भवति। फेसबुक फ्रेंडतः प्रेमतः बन्धुत्व विवाहः अपि भवति। अस्मिन् उपन्यासे तथैव जातम्। तत्र नायिका नायकः प्रथमदर्शनं फेसबुक मध्ये जातम्। फेसबुक दर्शनात् अनन्तरम् अनयोः मध्ये प्रेम अपि सञ्जात। प्रेमतः परिवारस्य समन्वयं नीत्वा अनयोः विवाहम् अपि भविष्यति, एतत् अपि निश्चितं जातम्। तर्हि अभयानन्द महोदय गुरुपादाः सन्ति, ये जे जानन्ति। तर्हि एकवारं किं कृतवान्, गुरु तत्र एषा नायिका अस्ति ताम् आहूतवती। किमर्थम् आहूतवती, तदपि तत्र आगच्छति शकुन्तला। आश्रमे शकुन्तला विषयम् आधारीकृत्य पाण्डुलिपि वर्तते। पंचम अंकतः परम पाण्डुलिप्याः विषयमस्ति पंचम अंकतः परम। अतः गुरु जानाति उज्जयिनी निवासिनी एषा नायिका कालिदासं पठितवती। कालिदासस्य शकुन्तलां सम्यक्तया अपि पठितवती। अतः गुरु प्रतीक्षाम् आहूतवान्, आगत्य अत्र किं शकुन्तला किम् अस्ति पठतु। पुनः एषः नायकः अस्य अनुभवः अस्ति, तमपि आहूतवान्। तर्हि नायक नायिकायाः प्रथमदर्शनं तत्रैव भवति आश्रम मध्ये। यदा अहं चिन्तयति नलदमयन्ति तत्र प्रथम पत्रप्रेरण हंसद्वारा जातं प्रथम परिचयं, किन्तु प्रथमदर्शनम् अनन्तरं भवति। तथैव अत्र फेसबुक द्वारा प्रेम सञ्जात, विवाहम् अपि निश्चितं, परन्तु प्रथमदर्शनम् अनन्तरम् आश्रमे भवति। तत्र माध्यमं भवति शकुन्तला। शकुन्तला विषयं नीत्वा एकं पात्रस्य विषये तत् प्रतीक्षा वदति। तद् भवति उपन्यासस्य मूल विषयं। सम्प्रति कथामुखं यत्किमपि मया उक्तं तदेव कथामुखं। कथामुखम् अनन्तरं विषयम् आगच्छति। एकं पात्र आगत्य विषयं वदति। चतुर्थ अंकम् अनन्तरं पंचम अंके यत्किमपि सञ्जातं तदुपरि विषयं चलति। विषयं समाप्य उपन्यासस्य समाप्तिः भवति। एतत् भवति अकथितं किञ्चित् इति विषयस्य मूलं विषयवस्तु। अनन्तरम् आगच्छति उपन्यासे एकमस्ति मर्त्यप्रवासः। मर्त्यप्रवासः विषयं श्रुत्वा वयं जानीमः किं भवितुमर्हति, परन्तु उपन्यासोऽयं कोरोना काले लिखितं। कोरोना काले बहूनि काव्यानि लिखितानि। बहूनि तत्र कोरोना काले लिखितम् एकः उपन्यासः अस्ति मर्त्यप्रवासः। कोरोना विषाणु द्वारा मानवानां यत् मनसि
प्रतिनियतम चिंतनम आगतम तस्य चिंतनस्य भावात्मकं प्रतिफलनं भवति मर्त्य प्रवासः। प्रवास यात्रा क्षणिकः तथैव मनसः चिंतनं कोरोना काले सर्वत्र भ्रमत्येव। सर्वे मानवाः जीवलोके स्थिर निवासार्थं नायति परन्तु इच्छन्ति किन्तु सर्वे इच्छन्ति अहं स्थिरः परन्तु कोऽपि स्थिरः नास्ति अत्र। अहनि अहनि भूतानि गच्छन्ति यम मन्दिरं वयं श्रुतं किल। इतरे स्थायित्वम् इच्छन्ति किमाश्चर्यं ततः परं परन्तु सर्वे इच्छन्ति एषः मम निवासः परन्तु निवासः नास्ति। वयं सर्वे प्रवासे आगतवन्तः तत्र मर्त्य प्रवासार्थम् आगतवन्तः। कथं प्रवासः सर्वेषां मनसि तदेव चिन्तनं कदा मम समयः आगमिष्यति कदा मम समयः कोरोना काले मम समयः कदा आगमिष्यति सर्वेषां मनसि चिन्तनं जातं। तदुपरि विषयम् आधारीकृत्य उपन्यासः। उपन्यासस्य नायकः निरञ्जनः। निरञ्जनः अस्ति बाल्यादारभ्य कथं जीवन दृष्टि प्राप्तवान् कथं च जीवन कला शिक्षितवान् इति नाना घटना वर्णयन्ति कवि उपन्यासकारः अत्र। सः अन्येषु गुणान् पश्यन् आनन्दम् आश्चर्यं कथम् अनुभवति। निरञ्जनस्य विषयं नीत्वा अत्र नायकः निरञ्जनः तदुपरि विषयं नीत्वा उपन्यासः लिखितमस्ति उपन्यासकारः। तत्र किमस्ति निरञ्जनः तत्र आदर्श प्रवासी नायकः। नायकः अपि प्रवासी अस्ति। तस्य जीवलोक प्रवासस्य एकैकं वृत्तान्तं कथम् अन्येषां हितं करोति सुखं जनयति कथम् अन्तरां च स्वस्य इतरेषां च तोषं करोतनोति एतत् सर्वं दर्शयति अत्र। तत्र अपरेषाम् उपकारः हितकरणं चेति जीवनस्य सार्थकतां सम्पादयति इति मूलं तत्त्वं निरूपयति अयं मर्त्य प्रवासः। मर्त्यः इति मृत्युना गृहीत जन्तुः न तु मुमुर्षुः। मर्त्यः मानवः स्वस्य नश्वरतात् अभिज्ञाय सुखं जीवनं यापयेत्। शतं वर्षाणि जिजीविषुः स्वकर्मभिः अन्यानपि सुखयन् जीवनयात्रा कुर्वन्। इमं शिव सन्देशं सत्यदर्शनं च कारयति कथाकारः अस्मिन् उपन्यासे। तस्मात् मर्त्य प्रवास नाम सार्थक्यम्। मर्त्ये सर्वे प्रवासार्थम् आगच्छन्ति इति यत् चिन्तनं तस्य कथं सत्यं भवति कोरोना विषयं नीत्वा अस्मिन् उपन्यासे उपन्यासकारः दर्शयति। अपरमेकम् उपन्यासः तृतीयम् अस्ति विसङ्गति। विसङ्गति विषयं स्मृत्वा वयं जानामः अत्र समानता नासीत् किञ्चित् शकुन्तला विषयं नीत्वा अपि अत्र लिखितम् अस्ति। कदा शकुन्तलायाः संगति विसङ्गति भवति कदा आगन्तुम् इच्छति पुनः नागच्छति कदा अङ्गुली अस्ति परन्तु दर्शनसमये अङ्गुली नास्ति कदा पिता भवति जदातिरिव शर्मिष्ठा तत्र पुत्र भविष्यति यदि पति मिलनं न भविष्यति पुत्र कदा जदातिरिव शर्मिष्ठा भविष्यति तत्र विसङ्गति कथं भवति। पौराणिक विषयं यद्यपि अस्ति परन्तु पौराणिकतायाः मूलभूत रहस्यम् अत्र नास्ति किञ्चित् सामान्य संकेततया अस्ति। अत्र किञ्चित् हिंदी साहित्यस्य श्रेष्ठ औपन्यासिकः प्रेमचन्द इत्यस्य किञ्चित् प्रभावमपि अत्र विसङ्गति इति उपन्यासे वयं द्रष्टुं पारयामः। अत्र किञ्चित् अस्ति अधिकम् अस्मिन् विषये संग्रहं न जातम्। अनन्तरं किमस्ति नाटक षोडशी अस्ति। 16 नाटकानां संग्रह अपि एकम् अस्ति। तत् भवति नाटक संग्रहस्य नाम भवति नरके कोलाहलः। नरके कोलाहलः इति नाटक संग्रहस्य नाम। संस्कृत लघु नाटक षोडशी। किम् अस्ति नाटकानां नामानि नाटकानां नामानि पश्यतु। नाम्ना वयं ज्ञातुं पारयामः नाटके किम् अस्ति। व्यङ्ग अस्ति। गवेषणाधारायां किञ्चित् अहं वदामि कथं गवेषणा कर्तुं वयं पारयामः महोदयस्य काव्यम् आधारेण। तत्र व्यङ्ग अस्ति हास्य अस्ति परन्तु ततः एव धारा आगमिष्यति। गवेषणाधारा अपि अस्ति। गवेषणाधारायाः अपि चिन्तनं तत्र मिलति। तत्र नाटकानां नामानि किम् अस्ति देवो न जानाति। द्वितीय नरके कोलाहलः। नरके कोलाहलः इति नाटकम् आधारीकृत्य तत्र नाटक संग्रहस्य नाम अस्ति नरके कोलाहलः। अनन्तरं भाटकी वृत्तम्।
अनन्तरम् उपायोपायतो लब्ध, अनन्तरं नूतन मर्कट न्यायः, अनन्तरम् अनुतीर्णता विजयम्, अनन्तरं भुजङ्गी प्रयातम्, अनन्तरं पाकनाटकीयम्, अनन्तरं यथा वञ्चकस्तथा रक्षक नरे, अनन्तरं नरे नारायणे स्वयं, अनन्तरम् अहं विवादाय, अनन्तरं कण्टके नैव कण्टकम्, अनन्तरं परिवर्तन व्याधिः, अनन्तरं भारत मातुः चिन्तनम्, अनन्तरं व्यवहार माम्, अनन्तरं व्यर्थदूतम् इति 16 नाटक संग्रहः। तत्र संस्कृते लघु नाटक 16 अत्र अस्ति। हास्य व्यङ्ग देशमातृकायाः बन्धनं, तन्माध्यमेन सचेतनता कथं भविष्यति, समाज सचेतनता, व्यक्ति सचेतनता, राष्ट्र सचेतनता, करणीय कार्ये प्रवृत्ति, अकरणीय कार्ये निवृत्ति यत् अस्ति तस्य चिन्तनं लघु नाटकम् अस्ति। लघु लघु नाटकं 15-20 निमेषेण नाटकं भविष्यति, तत्र तद् मिलति। तत्र नाटकद्वयस्य विषये किञ्चित् सामान्यं वदामि। प्रथम नाटक तत्र देवो न जानाति, देवो न जानाति, अथतो अस्ति देवो न जानाति, तद् अस्ति तत्र रूढि अस्ति। तत्र पात्राणि मात्र विष्णु नारद प्रहरी प्रत्यय प्रचण्ड लहरी। तत्र सामान्य वयं जानीमः, विषयोपरि न गच्छामि, वयं जानीमः तत्र किम् अस्ति, माता पिता, अनन्तरं पुत्र भातुस्पुत्र। माता पुत्रम् इच्छति, भातुस्पुत्रं नेच्छति, किन्तु पुत्रवञ्चकः धृतः, भातुस्पुत्रः विद्वान्, यथा यत्किमपि चिन्तनम् अस्मिन् नाटके तदेव अस्ति। तत्र देव मानवानाम् आधुनिक स्वरूपं समन्वयं भवति। देवतानां मानवानां यथा आधुनिक स्वरूपं, नारदः विष्णु मर्त्ये आगच्छन्ति दर्शनार्थं, कथं चलति, किमस्ति अत्र पुनः आधुनिकता कथं भवति, माता, परन्तु स लैपटॉप माध्यमेन चलचित्रं पश्यति महोदय। किन्तु उत्तर आधुनिक समये उत्तर आधुनिकतायाः पूर्णता प्रतिभाति कथं भवति, तथापि कोऽपि यदि गवेषणा कर्तुम् इच्छति, पूर्ण आधुनिकता, उत्तर आधुनिकता, विष्णु नारद एते सन्ति, परन्तु लैपटॉप माध्यमेन चलचित्रं पश्यति माता, पुनः माता तत्र लैपटॉप माध्यमेन चलचित्रं पश्यति। तत्र तथा स्वस्य पुत्र आगच्छति, किमेच्छति, परन्तु भातुस्पुत्र आगच्छति, दातुं नेच्छति। पुत्र कला विषय पठति, परन्तु विज्ञान विषय नीत्वा धनं ददाति, कला विषय पठति, आर्ट्स पठति, साइंस विषय निमित्तं धनं नयति गृहतः। तद् विषये किञ्चित् पुनः तत् भातुस्पुत्र आगच्छति, सः बहु विद्वान् अस्ति, परन्तु तस्य कृते किमपि नास्ति। माता अपि तत्र माता कुमाता न भवति, परन्तु अत्र माता कुमाता कं चिन्तनम् अस्ति, यत् समाजे किञ्चित् चलति किल, से समाजे यत् किञ्चित् चलति तस्य किञ्चित् प्रतिफलनम् अत्र भवति। तत्र पायसमपि यदा भातुस्पुत्र उद्योगार्थं गन्तुम् इच्छति, तत्र पायसम् अस्ति, परन्तु पायसं दातुं नेच्छति। वदति नाहि पायसं बिडाल खादितवान्, पायस कुत्र अस्ति, तदा एव एतदेव तत् किञ्चिदेव हास्यकरं विषयम् अस्ति। अग्रे न गच्छामि, न वदामि हास्यकरं विषयमपि किम् अस्ति अत्र। तत्र वदन्तु हास्यकरं मध्ये, हास्य माध्यमेन सचेतनता। तदा कः वदति, यथा अत्र किम् अस्ति, यत्र तस्य पुत्र आगच्छति किल, तत् पिता धार्मिकः अस्ति। पिता यथा आगच्छति, अच्युतं केशव राम नारायण इति गानं कृत्वा आगच्छति, तस्य पुत्र आगच्छति, कोलाबरी डांस कृत्वा आगच्छति। तो पिता वदारे किं कोलाबरी किं वदति, कि कोजागरी लक्ष्मी पूजा करती, कोजागरी लक्ष्मी वा, माने पिता जाने कोलागरी डांस की न जानाति, स पुत्र किं करोति, तत्र कोलाबरी डांस कृत्वा, कोलाबरी डांस तत् गानम् अस्ति, गायनं कृत्वा तत् धूपं दानं करोति। तत्र पिता वदति किं कोजागरी लक्ष्मी वा कोलागरी, तदेव किञ्चित् हास्यकरम् अस्ति। परन्तु जे छात्राः विपथे गच्छन्ति तेषां कृते सचेतनतामूलकं नाटकम् एकम् अस्ति। अनन्तरं द्वितीयं नाटकम् अस्ति नरके कोलाहलः, तदपि एकं विषयम् अस्ति। तदपि दृष्टं कुत्रापि उडिया भाषायां न जानामि, अत्र किञ्चित् छाया अस्ति वा नास्ति। एकः जनः तस्य मृतः न जातः, परन्तु जमदूतौ तं जनं नीत्वा गतवन्तौ जमपुरम्। तस्मिन् विषये नीत्वा नरके कोलाहलः, रेल स्थानके बन्धुद्वयम् सन्ति, निगम पिनाक किल
निगमः शयनं कृतवान् परन्तु जमदूतो आगत्य अन्यस्य स्थाने एष पिनाकं नीत्वा जमपुरं गतवन्तौ। अस्मिन् विषये किञ्चित् विषय अस्ति स्वर्ग अथवा स्वर्ग श्रेष्ठम् अथवा नरकं श्रेष्ठम्, स्वर्गे गन्तव्यम् अथवा नरके गन्तव्यम् तदुपरि विषयमस्ति। किन्तु अत्रापि आधुनिकता अस्ति। अत्रापि तत्र एतस्य जमपुरं गतवान् पिनाकस्य मरणसमये नासीत्, परन्तु चित्रगुप्तम् इच्छति पृच्छति जमराजः चित्रगुप्त पश्यतु पश्यतु एतस्य विषये वदतु, परन्तु चित्रगुप्त कुत्रापि द्रष्टुं न पारयति। किमर्थम्? एतस्य मरणं समयं तु न सञ्जात, परन्तु एषः वारे कुत्र मां नीतवान्, अत्र दुर्गन्धः किमर्थं भवन्तु अत्र जमराजः भवति, भवान् राजा वदति, अत्र दुर्गन्धः किमर्थम्? अत्र किञ्चित् कटाक्षेन व्यङ्ग्येन एतत् सर्वम् अस्ति। अत्रापि आधुनिकता, अत्रापि कंप्यूटर मोबाइल स वदति एषः गतवान्, अरे जमराज भवतः पार्श्वे किं कंप्यूटर नास्ति, मोबाइल नास्ति कि मम विषये किं अस्ति, कुत्र पश्यति? अरे कंप्यूटर पश्यति चेत् तुरन्त आगमिष्यति, मोबाइल पश्यति चेत् तुरन्तम् आगमिष्यति। पश्यति कः एषः चित्रगुप्त वृद्धः, एतस्य तु मरण समय सञ्जात, मां किमर्थं न आनीतवान्? तथा किञ्चित् हास्यव्यङ्ग्यस्थलेन तत्र कुत्रापि स्वच्छता परिवेश सचेतनतायाः उपरि कुत्रापि अस्वच्छ सर्वत्र एव कथं वयम् अस्माकं परिवेश नास्ति, सर्वत्र एव दूषितः अस्ति, तस्मिन् विषये किञ्चित् सचेतनता अस्ति, तथापि किन्तु आधुनिकता अस्ति। एतद् किञ्चित् इतोपि अधिकं संग्रहं सम्प्रति न सञ्जातः, एतत् तथा एव। तर्हि गवेषणा कथं भविष्यति? तृतीय बिन्दुः अस्ति, मम गवेषणा वयं कथं कर्तुं पारयामः? अहं वक्तुं पारयामि, अहं वदामि प्रायतः सर्वत्र यथा उपन्यासे यथा नाटके तथा एव सर्वत्र आधुनिकता प्रतिभाति। आधुनिकतां विहाय अन्य किमपि नास्ति। अपरम् एकं महोदयस्य अनुवाद पुस्तकम् अस्ति, तस्मिन् विषये किञ्चित् मम अधिकं सङ्ग्रहः नास्ति। अनन्तरम् अनुवाद पुस्तकविषये किञ्चित् वदामि। एकम् अनुवाद पुस्तकम् अस्ति कनियान् राजकुमार, फ्रेंच इति अनुवाद विषयमस्ति। फ्रेंच इति एकं पुस्तकम् अस्ति, फ्रेंच पुस्तकतः तदेव कनियान् राजकुमारम् इति विषयमेकम् अस्ति। तत्र अस्ति फ्रेंच मध्ये किमस्ति? फ्रेंच तः अनुवाद द्वयम् अस्ति, एक फ्रेंच तः एक ओडियातः। फ्रेंच तः कनियान् राजकुमार और ओडियातः अमृतफलम्। अमृतफलमपि वयं जानीमः, अमृतफल विषयं तु वयं जानीमः, यथा अस्माकं राजा भर्तृहरि विषयं नीत्वा फलम् एकः जोगी फलं दत्तवान्, फलं पुनः गत्वा राजस्य तत्र भर्तृहरि पार्श्वम् आगतवान्, तद् विषयं नीत्वा एकम् अस्ति। विशेष द्वितीय भागम् अस्ति, तत् सिन्धुमती इति राणी मूलं विषयम् अस्ति, तदेव उपन्यासस्य विषयमस्ति सिन्धुमती नीत्वा, किन्तु पिङ्गला विषयं नीत्वा न। तदुपरि मूल अस्ति अमृतफलं विषयम्। अमृतफल विषयं तु तदेव, अहं किञ्चित् तस्य सङ्ग्रहं न कर्तुं न सक्षमः, किन्तु तदेव अमृतफल एकम् अनुवादम्, अपरम् अस्ति कनियान् राजकुमार। अनुवाद द्वयम् अस्ति महोदयस्य एतावत्। इतोपि अग्रे भविष्यति। हिन्दी भाषायामपि महोदयस्य अस्ति पुस्तकद्वयम्, एकं तु अनुवादः सञ्जातः, अपरमपि हिन्दी पुस्तकम् अस्ति, पुस्तकद्वयम् अस्ति हिन्दी भाषाया, अस्तु वा? अनन्तरं पारावार के पार शेष कथन, पारावार के पार और शेष कथन दो हिंदी पुस्तकमपि अस्ति महोदयस्य। तर्हि गवेषणाधारा किम् अस्ति? भ्रमण विषयं नीत्वा यदि वयं लिखामः तर्हि इतः स्पष्टं ज्ञानं भविष्यति। कथं लिखामः? लघु लघु विषयं नीत्वा कथं बृहत् चिन्तनं वयं कर्तुं पारयामः। प्यारिस् नगरी सुन्दरी अस्ति, आकर्षणीया अस्ति, लोभनीया अस्ति, रमणीया अस्ति। तदुपरि भ्रमण विषयं नीत्वा यदि कोऽपि किञ्चित् कर्तुम् इच्छति ततः पुरस्तात् प्यारिस् तः वयं ज्ञातुं पारयामः। मौलिकता प्रतिभाति, सर्वं विषयमस्ति मौलिकता। मूलं किमस्ति? मौलिकता कथं काव्ये वर्तते, मौलिकता धारा कथं काव्ये अस्ति, तदपि चिन्तनम् अत्र वयं कर्तुं पारयामः। अकथितं किञ्चित् पुस्तकम् अस्ति, तत्र विशेषतः अकथितं पुस्तकं चिन्तनं कृत्वा वयम् अन्यत्रापि चिन्तनं कर्तुं पारयामः। शकुन्तलायाः पंचम अंकतः अनन्तरम् एकं चिन्तनं सर्वे वदन्ति, सारङ्गः शारद्वत सर्वे आगत्य वदति, न किमपि जातं, किं जातं, चिन्तनं नूतनता आगच्छति। तदेव
वयं कथं गवेषणायाः पाथेय भविष्यति यदि नूतन धारा नूतन चिन्तनं नूतन आशयं नीत्वा वयं कर्तुं पारयाम। मर्त्य प्रवास यद्यपि रसपूर्णमस्ति परन्तु रसपूर्णतः वयं कथम् उपन्यास पुनः अपरं गवेषणाधारा किम् आगमिष्यति लघु लघु वाक्यम् उपन्यासे यत् समास बहुल वाक्यं न गद्यस्य लक्षणं यत् किमपि अस्ति तत्र अति लघु वाक्यम् अस्ति अल्प सुगम ही वाक्य एव उपन्यासस्य संयोजनं जातम्। उपन्यासस्य लघुकरणं कथं भवति समास बहुलेन लघु समासेन संयोजितं पद्यम्। अनन्तरं वयं तत्र आधुनिकतायाः चिन्तनं प्रकाशम् उत्तर आधुनिके समये कथं प्रेम्णः परिणति उत्तर आधुनिके समये प्रेम्णः परिणतिः कथं यत् फेसबुक प्रेम भवति किल अत्र उपन्यासम् अहं मया द्रष्टुं सर्व पश्यतु एकवारम् उपन्यासस्य अत्यन्त रमणीयम् अस्ति यत् उपन्यासम् अस्ति अकथितं किञ्चित् रमणीयम् अस्ति फेस सम्प्रति भवति वयं जानीमः फेसबुक तः प्रेम भवति तत्र विवाह भवति तत्र साहित्य अपि अस्ति 2020 मध्ये मन्ये पुस्तकं प्रकाशितं तत्र आधुनिकता संपूर्ण आधुनिकता उत्तर आधुनिकता साइंस एंड टेक्नोलॉजी विज्ञान एंड प्रौद्योगिकी कथं साहित्ये वर्तते तदुपरि यदि गवेषणा वयं कर्तुं पश्यामः तर्हि प्रत्येकस्मिन् काव्ये प्रत्येकस्मिन् उपन्यासे भ्रमण काव्ये नाटक समन्वये तत्र साइंस एंड टेक्नोलॉजी विज्ञान प्रौद्योगिकी विषयम् अस्ति एव। अतः ततः किंचित महोदयस्य तो इतोपि अस्ति अग्रे अपि कार्यं कुर्मः चेत् इतोपि अधिकं ज्ञातुं पारयामः। धन्यवाद महोदय। धन्यवादाः आचार्याः डॉक्टर जगमोहन आचार्य महोदयाः भवन्तः सम्यक् रूपेण गोपबन्धु मिश्र कृतिषु कथं गवेषणा भवितुमर्हति अस्मिन् विषये भवन्तः आलोचितवन्तः। वयं जानीमः यथा अस्माकम् आधारपुरुषाः प्रतिपादितवन्तः गोपबन्धु मिश्र महोदयाः भवन्ति उत्कलीयाः तत्र अस्माकम् आधारपुरुषाः तेषां विषयं तत्र त्रिषु विभागेषु विभज्य अत्र उपस्थापितवन्तः। प्रथमतः कवेः वैयक्तिक परिचयः अनन्तरं भवति कवेः कृतयः अनन्तरं तेषां काव्यानाम् उपरि कथं गवेषणं कर्तुं पारयेयुः अस्माकं छात्राः अस्मिन् विषये ते धारणाम् अत्र उपस्थापितवन्तः। यथा ते उक्तवन्तः गोपबन्धु मिश्र महोदयाः नवदुर्ग अर्थात नयागढ़ इति मंडले बिरुडा इति ग्रामे तस्य जन्म अभवत्। अपर्ति मिश्र भवति कवेः पिता, सोनादेवी भवति तस्य माता। जन्म अक्टोबर मासस्य 13 दिवसे 1953 ख्रीष्टाब्दे अभवत् गोपबन्धु मिश्र महोदयानां। तत्र सदाशिव केन्द्रीय विश्वविद्यालयतः माने सदाशिव केन्द्र विद्यापीठ इति आसीत् आदौ। ततः व्याकरण विषये आचार्यं कृत्वा पुनः शान्तिनिकेतनतः व्याकरण विषये अपि एमए इति कृत्वा अनन्तरं कृत् प्रत्ययानाम् उपरि ते डिलीट इति उपाधिम् अपि प्राप्तवन्तः। आदौ आरा नगरे तत्र कार्यं कृतवान् अस्माकं कविः। अनन्तरं स BHU अर्थात बनारस हिंदू यूनिवर्सिटी मध्ये आचार्य रूपेण तत्र नियुक्तः अभवत् अस्माकं कविः। तत्र सोमनाथ विश्वविद्यालयस्य ते अपि कुलपतयः आसन्। बहुवारं विदेशगमनं ते कृतवन्तः। तत्र ICCR मध्ये सहयोगेन तत्र प्यारिस् नगरं प्रति ते गतवन्तः। अस्मिन् काले ते बहु देशम् अपि अटनं कृतवन्तः यथा जर्मन, बेल्जियम, इटली एवं प्रकारेण बहु देशान् ते तत्र भ्रमितवन्तः। तत्र न केवलम् इमे गोपबन्धु मिश्र महोदयाः प्राध्यापकाः अपितु तेषां सांगठनिकी शक्ति अपि महती आसीत्। महान् संगठकः इमे आसन्। संस्कृत भारत्याः राष्ट्रीय अध्यक्ष रूपेण इदं
इदानीं ते राराजन्ते। तत्र ते बहुभिः सम्मानैः ते सम्मानिताः सन्ति। तत्र हरियाणा सम्मानेन तत्र हीरायमा सम्मानेन प्यारिसितः सम्मानिताः सन्ति। 2018 मध्ये विशिष्ट पुरस्कारं ते प्राप्तवन्तः। 2023 केन्द्रीय साहित्य एकाडेमी पक्षतः अनुवाद पुस्तकार्थम् अमृतफलम् इत्यर्थं ते अपि पुरस्कृताः सन्ति। तत्र महर्षि नारद पुरस्कारेण अपि उत्तर प्रदेश संस्कृत एकाडेमी पक्षतः ते अपि पुरस्कृताः सन्ति। एवं प्रकारेण अस्माकम् आधारपुरुषाः गोपबन्धु मिश्राणां परिचय विषये अत्र ते उपस्थापितवन्तः। पुनश्च ते आलोचितवन्तः तेषां कृति विषये। तत्र कृतिः भागचतुष्टयेन विभक्ताः सन्ति। तत्र जात्रा भागचतुष्टयं तत्र जात्रा संस्मरणं तत्र पुरस्तात् प्यारिस् तत्र हिंदी भाषया पारावार के पार इति एवं तत्र तेषां कृतिः वर्तते। पुनश्च द्वितीया कृतिः भवति उपन्यासः। उपन्यासत्रयं तेषां विद्यते। तत्र अकथितं किञ्चित् तत्र अभिज्ञानशकुन्तलम् इति नाटकस्य पंचम अंकतः किं भवति, चतुर्थ अंकात् अनन्तरं किं भवति, एवं प्रकारेण आख्यानकं स्वीकृत्य ते नाटकस्य विषयवस्तु प्रतिपादितवन्तः। तत्र नायिका भवति प्रतीक्षा, उज्जयिनी निवासिनी जा। तत्र भोपाल वास्तव्य नायकः भवति अनुभवः। अनयोर्मध्ये फेसबुक माध्यमेन कथं प्रेम भवति, तत्र आश्रमे आगत्य तेषां कथं साक्षात्कार भवति। अनन्तरम् अभिज्ञानशकुन्तलम् इति नाटकस्य पंचम अंके किं भवति, एतत् सर्वं ते तत्र भिन्नं भिन्नं पात्रम् आगत्य तत्र विषयम् उपस्थापयन्ति। पुनश्च मर्त्यप्रवासः अयम् उपन्यासः भवति कोरोना काले विरचितो अस्ति। तत्र सर्वे जनाः इच्छन्ति मर्त्ये स्थायीरूपेण स्थातुं। वयं जानीमः जातस्य हि ध्रुवमृत्यु। ये अत्र जन्मग्रहणं कृतवन्तः ते एकदिनम् अवश्यमेव मृत्युं प्राप्स्यन्ति इत्यत्र नास्ति सन्देहस्य लेशः। अत्र नायकः भवति निरञ्जनः। अस्मिन् विषये ते सम्यक् आलोचितवन्तः। तृतीय उपन्यासः भवति विसङ्गतिः। विसङ्गतिः इति नाम्ना नामतः वयं ज्ञातुं पारयामः तत्र कथं विसङ्गतिः नाम तत्र समन्वयस्य अभावः वर्तते। अस्मिन् विषये वयं ज्ञातुं पारयामः। अत्र आधारपुरुषाः सम्यक् रूपेण प्रतिपादितवन्तः। अनन्तरं गोपबन्धु मिश्र महोदयानां तत्र नाटकचक्रम् इति वक्तुं पारयामः। तत्र 16 नाटकानां संग्रह वर्तते। यथा नरके कोलाहलः, तत्र देवो न जानाति, भाटकी वृत्तं, नूतन मर्कटन्यायः, पुनश्च कण्टके नैव कण्टकं, व्यर्थ दूतम् इति एवं प्रकारेण तत्र 16 नाटकानि अत्र सन्ति। येषु नाटकेषु कथं व्यङ्ग्य कथं हास्यम् अत्र सन्निहितमस्ति, अत्र सर्वम् अस्माकम् आचार्याः अस्माकम् आधारपुरुषाः उदाहरण पुरस्सरम् अत्र आलोचितवन्तः। अस्माकं छात्राः अवश्यमेव अत्र उपकृताः भविष्यन्ति। यदि केचन अस्माकं गवेषकाः गवेषणं कर्तुम् इच्छन्ति तर्हि गोपबन्धु मिश्राणां 16 नाटकानि यानि सन्ति तानि आधारीकृत्य ते अपि गवेषणं कर्तुं प्रभवेयुः। अत्र गवेषणाधारा विषये अस्माकम् आधारपुरुषाः यत्किमपि प्रतिपादितवन्तः तत्र उपन्यासे, नाटके, काव्ये कथम् आधुनिकता दरीदृश्यते। न केवलम् आधुनिकता, उत्तराधुनिकता। अर्थात् यदा फेसबुक मध्ये प्रेम भवति, एतद् भवति माने अत्यंत आधुनिकी व्यवस्था। अत्र कथं वर्तते गोपबन्धु मिश्र महोदयानां नाटके, उपन्यासे, अस्मिन् विषये अपि गवेषकाः गवेषणं कर्तुं पारयिष्यन्ति। पुनश्च तत्र ते अपि कथितवन्तः कन्यान राजकुमारः अनुवाद पुस्तकम् अमृतफलम् उत्कलभाषया यद् अस्ति, यस्य कृते ते पुरस्कृताः सन्ति। एवं प्रकारेण ते
सम्यक रूपेण अत्र आलोचितवन्तः। विज्ञान प्रौद्योगिकी विज्ञानस्य कथं प्रभावः गोपबन्धु मिश्र महोदयानां काव्ये नाटके उपन्यासे अस्मिन् विषये यदि गवेषकाः गवेषणं कर्तुम् इच्छन्ति तर्हि ते सम्यक् रूपेण गवेषणं कर्तुं प्रभवेयुः। अस्तु, अस्माकम् आचार्याः जगमोहन आचार्य महोदयाः गोपबन्धु मिश्राणां जे सर्वाः कृतयः आसन् तासां कृतीनाम् उपरि सम्यक् आलोचितवन्तः इति हेतोः व्यासश्री परिवार पक्षतः तेषां कृते अहं साधुवादं कृतज्ञतां विनिवेदयामि। अत्र अस्माभिः सह बहवः गवेषकाः, बहवः शोधछात्राः, बहवः शोधनिर्देशकाः अपि संयोजिताः सन्ति। यथा अस्माकं टेक्निकल सपोर्ट सिस्टम सपोर्ट यः करोति विश्वनाथ महातो अत्र दिल्लीतः तत्र संयोजनं करोति सर्वं। तत्र चंदन महांती, दैतारी द्विवेदी, दामिनी राय, डॉक्टर सुनेली देई महोदया गंगाधर मेहर विश्वविद्यालयतः संयोजिताः सन्ति। अस्माकं डॉक्टर प्रकाश चंद्र मिश्र महोदयाः अत्रापि सन्ति। अस्माकं कनिष्ठ भ्रातृकल्पः गतिकृष्ण पाणिग्राही महोदया झारखंडतः सन्ति। पाटलिपुत्रतः संयोजिताः सन्ति GS चौधरी महोदयाः, ते अपि संस्कृतप्रेमिणः भवन्ति। पुनश्च तत्र कामाक्षी चैनल महोदयाः अपि अस्माभिः सह संयोजिताः सन्ति। NR चौधरी केरलतः, नारायणन नम्बूदिरी महोदयाः, अस्माकं संस्कृत एक्सप्रेस अस्माकं समेषां प्रियाः प्रोफेसर सत्यनारायण आचार्य महोदयाः अपि अत्र संयोजिताः सन्ति। अस्माकम् अहोभाग्यम्। अपि च अपरे जे भवन्ति प्रसिद्धाः साहित्यिकाः अलङ्कारिकाः प्रोफेसर सुशांत कुमार राज महोदयाः सदाशिव केन्द्रीय विश्वविद्यालयतः पुरीतः संयोजिताः सन्ति। आसामतः संयोजिताः सन्ति रुणिमा शर्मा महोदयाः। तत्र सदाशिव द्विवेदिनः अत्र उपस्थिताः सन्ति। एतदतिरिक्तं शोभा मंडल, सुब्रत सरकार अस्माकं गवेषकः, सुनंदा दे अस्माकं कार्यक्रमस्य जे भवन्ति निर्देशकाः उमाकान्त पंडा महोदयः, हरिदा मल्ला महोदयः, एवं प्रकारेण बहवः शोधछात्राः शोध निर्देशकाः अत्र संयोजिताः सन्ति। इति हेतु समेषां कृते अहं व्यासश्री परिवार पक्षतः साधुवादं धन्यवादं कृतज्ञतां च व्याहरामि। पुनः आगामिनि भानुवासरे अस्माकं कः कार्यक्रमः भविष्यति यदि काचित् सूचना वर्तते तर्हि इदानीम् आचार्यान् बुद्धेश्वर षडङ्गी महोदयान् ते कृपया अत्र उपस्थापयन्तु। धन्यवादाः अस्माकं प्रशांत कुमार मौला महोदयाः, भवतां कृते अपि धन्यवादं व्याहरामः। अद्य सम्यक्तया एव संस्कृत साहित्ये नवीना दृष्टि, वैज्ञानिकी दृष्टि, प्राद्योगिकी दृष्टि अपि च पाश्चात्य भाषा निबद्धानां काव्यानाम् अनुवादात्मक कार्यक्रमः, अनुवादात्मकं कार्यं येषु विषयेषु यथा भासस्य नाटकचक्रं तथा गोपबन्धुमिश्रस्य नाटकचक्रं तत्सर्वम् अस्माकं नवीनगवेषकाणां कृते काञ्चित् नवीनां दिशाम् एव प्रदर्शयति। अतः अवश्यमेव इयम् आलोचना सर्वेषां हितकारिणी स्यात्। संस्कृतक्षेत्रे नवीनस्तम्भः स्यात्। सर्वेषाम् अस्माकं प्रियाः भवन्ति गोपबन्धुमिश्र महोदयाः। आगामिनि भानुवासरे एव आसामतः ये सन्ति अस्माकम् अत्रेय महोदयाः, कमल अत्रेय महोदयाः, ते एव आगमिष्यन्ति। तेषां विषये इदानीं यावत् न स्थिरीकृतः, ते एव विषयं प्रयच्छन्ति। अस्तु, इदानीं समयः अपि सम्यक् अस्ति। समीचीने काले जगमोहन मिश्र महोदयाः यतोहि समाप्तं कृतवन्तः, तेषां कृते साधुवादाः। ये विद्वांसः अत्र सन्ति सर्वेषां कृते साधुवादाः। इदानीं मनोरञ्जने अस्माकम् उमाकान्त पंडा महोदयाः शान्तिमन्त्रम् उपस्थापयन्ति। श्री गुरुभ्यो नमः। हरि ओम। ओम देहो शांति, अंतरिक्षम शांति, पृथ्वी शांति, रापः शांति, ओषधय शांति, वनस्पतय शांति, विश्वे देवा शांति, ब्रह्म शांति, सर्वं शांति, शांतिरेव शांति, समा शांतिरेधि।
ओम शांति शांति शांति। ओम सर्वेभ्यो नमो नमः। सर्वे अनम्यूट कुर्वन्तु। विश्व कल्याणार्थं प्रार्थनां करिष्यामः। सर्वे सुखिनः सर्वे पश्यन्तु सर्वेभ्यो नमो नमः। जयतु भारतम, जयतु भारतम, जयतु नमो नमः। जयतु व्यासायनम, जयतु सर्वेभ्यो नमो नमः। अनुसंधानम नमो नमः। जय जगन्नाथ। नारायण महोदय जय जगन्नाथ। भवतां तत्र केरल